परमेश्वरस्तुतिः वसिष्ठकृतं लिंगमूर्तिं शिवं स्तुत्वा गायत्र्या योगमाप्तवान् निर्वाणं परमं ब्रह्मा वसिष्ठोन्न च शङ्करात् नमः कनकलिंगाय वेदलिंगाय वै नमः नमः परमलिंगाय व्योमलिंगायै वै नमः नमः सहस्रलिंगाय वाहिनीलिंगाय वै नमः नमः पुराणलिंगाय श्रुतिलिंगाय वै नमः नमः पाताललिंगाय ब्रह्मलिंगाय वै नमः नमो रहस्यलिंगाय सप्तद्वीपोर्ध्वलिंगिने नमः सर्वात्मलिंगाय सर्वलोकांगलिंगिने नमस्त्वयक्तलिंगाय बुद्धिलिंगाय वै नमः नमोऽहंकारलिंगाय भूतलिंगाय वै नमः नमः इंद्रियलिंगाय नमस्तान्मात्रलिंगिने नमः पुरुषलिंगाय भावलिंगाय वै नमः नमो रजोर्धलिंगाय सत्वलिंगाय वै नमः नमस्ते भवलिंगाय नमस्त्रैगुण्यलिंगिने नमो नागतलिंगाय तेजोलिंगाय वै नमः नमो वायुर्ध्वलिंगाय श्रुतिलिंगाय वै नमः नमस्ते धर्वलिंगाय सामलिंगाय वै नमः नमो यज्ञांगलिंगाय यज्ञलिंगाय वै नमः नमस्ते तत्वलिंगाय देवानुगतलिंगिने दिशनः परमं योगमं पत्यं मच्चमं तथा ब्रह्मचैवाक्षयं देवसमं चैव परं विभो अक्षयत्वं च वशंस धर्मे च मतिमक्षयाम् अग्निर्वाच वसिष्ठेन स्तुतः शम्भुसुष्टः श्रीपर्वते पुरा वसिष्ठाय वरं दत्त्वा तैत्रेवान्तर्यधीयता इत्याग्ने महापुराणे सप्तदशाधिकद्विशततमोऽध्याये वसिष्ठकृता परमेश्वरस्तुतिः।